श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। श्री वेदान्तदेशिक वैभव प्रकाशिक சோழசிம்மபுரம் தொட்டையாச்சாரியராலே இயற்றப்பட்டது. சுவாமி ஸ்ரீ வேதாந்ததேசிகனுடைய அத்தியாச்சரியமான சரித்திரத்தை முழுவதுமாக நமக்கு விளக்கித் தருமது. உயர்ந்த இந்த ஸ்தோத்திரத்தை பாராயணம் செய்வதாலோ கேட்பதாலோ நமக்கு சுவாமி ஸ்ரீ வேதாந்ததேசிகனுடைய பரிபூர்ணமான அனுகிரகம் கிடைக்கும். குறிப்பாக கல்வியில் பின்தங்கியுள்ள மாணவர்கள் சிறப்பான வித்யாபிவிருத்தியை அடைந்து எதிர்காலத்தில் வெகு சிறப்பாக பிரகாசிப்பார்கள். கவிவாதிஷிரோரத்னம் கல்யாண குணபூஷணம் விஸ்வாமித்ரான்வயாப்தீந்தும் வேதாந்த குருமாஸ்ரயே वेङ्कटेशस्य सङ्कल्पात् विश्वामित्रकुलाम्बुधौ घण्टावतीर्णायन्मूर्त्या तं देशिकवरं भजे काञ्च्यां नभस्य श्रोणायाम् अनन्तार्यगुरोस्सुतः जातो यो जनभाग्येन श्रीमन्तं तमहं भजे जातकर्मादिकं सर्वं पिता यस्याकरोद्गुरोः तं वेङ्कटेशमनिशं तोतारं वासुतं भजे अस्माकं भवसञ्चारशान्तये विबुधाधिपः पद्भ्यां चचारयो भूम्यां तं वन्दे वेङ्कटाधिपं तृतीयाब्दे गुरोर्यस्य चूडाकर्मा करोत्पिता पुण्डरीकाक्षपौत्रं तं पुरुषश्रेष्ठमाश्रये अक्षराणि ततः सर्वान् याचार्यात् गुरुरग्रहीत् यस्तं वेङ्कटनाथार्यं वन्दे मतिमताम्बरम् अनन्तार्यगुरुर्यस्य पितानन्तगुणोज्ज्वलः ब्रह्मोपदेशमकरोत् तं भजे ब्राह्मणोत्तमं मातुलातकिलाम्नायान् मतिमानग्रहीच्छयः पुनरुच्चारणापेक्षारहितं तं गुरुं भजे शुद्धां कन्यां शुभाचारां तुल्यलक्षणसंयुताम् उपयेमे विधानेन यो गुरुस्तं भजाम्यहम् मीमांसातर्कशब्दादिशास्त्राण्यपि च मातुलात् अवापविंशत्यब्दे यः तं विद्यानिधिमाश्रये आत्रेयरामानुजदेशिकेन्द्रात् अवाप्य वेदान्तयुगं पुनर्यः मंत्रं च गारुत्मतमापतस्मात् तमाश्रये वेङ्कटदेशिकेन्द्रं काञ्च्या विनिष्क्रम्य ततो महात्मा सम्प्राप्य नागेन्द्रपुरं गुरुर्यः ध्यायन् गरुत्मन्तमुवास तस्मिन् तं वेदचूडा गुरुमाश्रयामः प्रीतेन सम्यक् गरुडेन तेन यस्योपदिष्टो हयवक्त्रमन्त्रः तं भक्तिवैराग्यगुणोपपन्नं श्रीमन्तमीडे श्रुतिशेखरार्यम् यस्तौषधाद्रौ नृहरेः समीपे ध्यायन् हयग्रीव पदाब्जमन्तः आह्लादशीताम्बुविलोचनोऽभूत् आम्नाय चूडा गुरुमाश्रयेतं स्थित्वा पुरो यस्य गुरोस्ववक्त्रलालासुधां वाजिमुखप्रसन्नः विश्राणयामास विबोधहेतुं तं वेदचूडार्यमहं प्रपद्ये हयाननस्तोत्रमथाभिरामं पक्षीन्द्रपञ्चाशतमप्यपूर्वां मुदावितेने विदुषाम्बरो यः तं वेङ्कटार्यं सततं स्मरामि अथाच्युतस्य स्तुतिमद्भुतार्थां 50 देवपतेश्च दिव्यां तदाज्ञया यो कृतसूर्यवर्यः तं वेङ्कटाधीशगुरुं प्रपद्ये त्रिरत्नगाथां नवरत्नमालां विचित्रडोला विषयांच गाथां चकार यः कन्तुकमुख्यगाथां तमाश्रये तत्त्वविदग्रगण्यं चक्रे गुरुर्यो घुटिकाख्यगाथां गाथां कुबेराक्षिविनोदनार्थां गाथाञ्च रम्यां परिहासयोग्यां तं भावये सर्वकलासु दक्षं
तत्रैव चक्रे परपक्षभङ्गं रम्यं विचित्रं रघुवीरगद्यं स्तोत्रं च यो गोपपतेरवोचत् तं वेङ्कटेशं शरणं प्रपद्ये नागेन्द्रपुर्यां स्वयमेव ख्यात्वा प्रहिं प्रशस्तां तदभिज्ञमान्यः यः सर्वतन्त्रेषु दुरन्धरत्वं प्रख्यापयामास गुरुं तमीडे तस्मात् गुरुः गोपपुरीमवाप्य देहल्यधीशं सुभगैर्वचोभिः स्तुत्वा च काञ्चीं प्रविवेशयस्तं वन्देयवादिद्विरदौघसिंहं क्रमेण देवं कमलासहायं प्रणम्य चागत्य गुरुस्वगेहं वराम्बितेने वरदस्तुतिं यः विभावये वेदशिरो गुरुं तं श्रीचिह्नमालां शरणागतेर्यः गाथां शुभां द्वारनामगाथां दिने विधेयामपि वैष्णवानां चर्याम्बितेने शरणं भजेतं हस्तिगिरिवैभवं यः गाथारूपार्थपञ्चकं रम्यं वेङ्कटनाथाचार्यः व्यतनुततमहं विभावये नित्यं शुभां गभीरां स्तुतिमष्टबाहोः यथोक्तकारिस्तुतिमप्युदारां कामासिकामर्त्यहरे स्तुतिं च चक्रे गुरुर्यस्तमहं प्रपद्ये दीपप्रकाशस्तुतिदीपभास दूरीकृतो येन हृदन्धकारः अस्माकमाम्नाय शिरो गुरुं तम् आदित्यवर्णं भजतां मनो मे समरपुङ्गवसंस्तुतिमद्भुताम् अकुरुतयो भुवि वेङ्कटदेशिकः शमदमादिगुणौकविभूषणं कविमृगेन्द्रगुरुं कलयामि तं हेतिराजविषयां स्तुतिं व्यधात् तस्य हेतिविषयां स्तुतिं च यः साधुवृन्दविनुतं तमाश्रये वेदमौलियुगदेशिकोत्तमं काले गुरुः प्रणिपतन् करिशैलनाथं काञ्चीपुरे सुखमुवास कवीडितो यः सद्यः सदा प्रकटयन् सकलार्थजातं तं वेङ्कटेश गुरुवर्यमहं प्रपद्ये निष्क्रम्य काञ्चीनगरात् कदाचित् शिष्यैः शुभाचारयुतैः सुधीभिः श्रीवेङ्कटक्ष्माभृतमापयस्तं सेवे त्रयीशेखरदेशिकेन्द्रं स्नात्वा सम्यक् सह बुधवरैः स्वामिनः पुष्करिण्यां धृत्वा वस्त्रद्वयमथ वरान् ऊर्ध्वपुण्ड्रान् दधानः श्रीशं देवं वृषगिरिपतिं प्राणमद्यो विनीतः त्रय्यन्तार्यं कविकिरिघटा पञ्चवक्त्रं भजेऽहं पादादिकेशं प्रणिपत्य सम्यक् श्रीवेङ्कटेशं श्रितपारिजातं प्रीतेन देवेन कृपाकटाक्षैः कटाक्षितो यस्तमहं भजामि श्रेयो जनानाम् उपपादयिष्यन् श्रीवेङ्कटाधीशदया स्तुतिं यः दिव्यां दयावारिनिधिर्वितेने तं वेङ्कटेशं प्रणमाम्यभीक्ष्णम् तत्र स्थितानां विदुषां हितार्थान् उपादिशत्यः कविवादिसिंहः तं ख्यातिपूजाविमुखं दयालुं त्रयीशिरो देशिकवर्यमीडे स्थानानि विष्णोस्तत औत्तराणि गत्वा गुरुर्यः प्रणिपत्य सम्यक् तत्रत्य सत्त्वस्थजनान् समीक्ष्य तेषां हितार्थानवदत्तमीडे रम्यान्ययोध्या प्रभृतीनि विष्टोः स्थानानि काञ्चानसमानि भूम्याम् इत्युच्चरन्यः पुनरेव काञ्चीं भेजे भजेतं परवादिसिंहम् कवितार्किककेसरिणा काञ्च्यां वसता कुदृष्टिसन्न्यासी वादे विनिर्जितोऽभूत् येन तमीडे त्रयीशिरः सूरिम् द्रोहं चिकीर्षुरस्मै महोदरत्वप्रदं पपौ सोम्भः तज्ञो गुरुरपि विदते स्तम्भे छिद्रं यथा स्रवेदम्भः सम्यक् श्रुत्वा वैभवं यस्य सूरेः सत्कारार्थं पत्रिकां प्रीतियुक्तः
विद्यारण्यः प्रेषयामास यस्मै त्रय्यन्तार्यं सन्ततं भावयेतम् शिलं किमित्यादिमुखान् गुरुर्यः श्लोकान् शुभान् प्रेषयति स्म तस्मै धने विरक्तं तृणतुल्यभूपं त्रय्यन्तसूरिं शरणं भजेतम् विद्यारण्यो विविधं वेङ्कटसूरेर्विशोध्य वैराग्यं यं विष्णोरवतारं मेने सेवेतमागमान्तगुरुम् श्रीरङ्गेन्दोः शासनं सूरिवर्यैः यस्मै शीघ्रं प्रेषितं वादिरोधे तस्मै भक्तिं कुर्वते ये नरास्तान् धन्यान् सेवे संस्तुवे चिन्तयामि रङ्गपतिशासनं यः धृत्वा शिरसा तदैव गुरुवर्यः रङ्गं प्रति प्रतस्थे रम्यगुणं तं निरन्तरं सेवे श्रीरङ्गमासाद्य ततः सुरं यं कवेरजायामवगाह्य सम्यक् दधौ गुरुर्यौ वसनं मनोज्ञं दिव्योर्ध्वपुण्ड्रानपि तं भजामि सेवाक्रमेण प्रणिपत्य देवं श्रीरङ्गनाथं कमलासहायं तद्ध्यानसोपानमुवाच यस्तं त्रय्यन्तसूरिं सततं स्मरामि रङ्गाधिराजेन कृपाकटाक्षैः कटाक्षितो यः कविवादिसिंहः आस्थानमापाखिलसूर्यवर्यैः तमाश्रये देशिकसार्वभौमम् जित्वा तदा वादिनमागमान्त गुरुर्वितेने शतदूषणीं यः तन्नाम संकीर्तन तत्परांस्तान् समाश्रये सर्वजनाभिपूज्यान् प्रीतेन रङ्गपतिना बहुमानपूर्वं वेदान्तयुग्ममनिशं प्रतिपादयानः अत्रैव सौम्यवसनित्यमितीरितो यः तं वेदमौलिगुरुमन्वहमाश्रयामः रङ्गेश यस्य पदाम्बुजं प्रणिपतन् धृत्वा तदाज्ञां शुभां त्रय्यन्तद्वयमेव सर्वविदुषां सम्यक् वदन् आदरात् कञ्चित्कालमुवास रङ्गनगरे यो वेङ्कटार्यः सुधीः तं वादिद्विरदूघसिंहमनघं भक्त्या प्रपद्ये अन्वहम् प्रख्यापयन्निगममौलियुगं बुधानां तद्रक्षणाय विविधाः कुरु सत्कृतिस्त्वम् इत्युक्तवान् यतिपतिः गुरवे तु यस्मै स्वप्ने तदद्भुतगुणं शरणं प्रपद्ये रङ्गपतिना सभायां दृष्ट्वा व्याख्यानकौशलं सूरेः वेदशिरोदेशिकता दत्ताया यस्मै तमाश्रये नित्यं तत्प्रेयस्या सर्वतन्त्रेषु दाक्ष्यं दत्तं यस्मै प्रीतया देशिकाय तस्मै भक्त्या कुर्वते ये तु सेवां तद्दासानां दास्यमभ्यर्थयेऽहम् सकलकुशलहेतोः सद्भिरभ्यर्थ्यमानः सरसिजनिलयायाः स्तोत्रमुर्व्यांश्च देव्याः व्यतनुतमधुरार्थं वेङ्कटेशो गुरुर्यः शमदमगुणभूषं तं शरण्यं भजेऽहम् गोदास्तुतिं गुणाढ्यां विदुषां प्रीत्यै विनिर्ममे यस्तं वेदान्तसूरिवर्यं वेङ्कटनाथं विभावये नित्यं दशावतारस्तुतिमद्भुतां यः दिव्यां गभीरां जनरक्षणार्थं विनिर्ममे वेङ्कटनाथवर्यः तं सर्वविद्याजलधिं भजेऽहम् शमधनैर्विबुधैर्मुहुरर्थितः सकलतन्त्रदुरन्धरदेशिकः इति पुरन्दरसप्ततिमादरात् अकृतयस्तमहं शरणं भजे विमलगुणविशिष्टं वीतदोषं विचित्रं
सहृदयहृदिधार्यं तत्त्वमुक्ताकलापं सकलकुशलहेतुं सर्वतन्त्रस्वतन्त्रः समतनुतगुरुः यस्तं भजे साधुसेव्यं सर्वार्थसिद्धिहेतुं सर्वज्ञो यः समस्तजीवातुं सर्वार्थसिद्धिमनघां चक्रे यस्थं समाश्रये सततं तत्त्वालोकनसाधनं तनुभृतां सन्नीतिसिद्धाञ्जनं चक्रे यः कविवादिपञ्चवदनः तं वेदचूडाः गुरुं ये केचिन्मनुजा भजन्ति भुवने तेषामहं धीमतां वीटीचेट इति प्रहृष्टमनसा वीथीषु संघुष्यतां निगमशिखरानुरोधात् नीते शुद्धिर्विनिर्मिता गुरुणा कविकथकपञ्चवक्त्रं कलये करुणामहोदधिं तमहं यो मीमांसां सेश्वरां व्याजहार तस्या रम्यां पादुकां वेङ्कटार्यः सद्भिः सेव्यां तत्त्वटीकाञ्च चक्रे तत्पादाब्जं सन्ततं चिन्तयामि अधिकरणदर्पणं यः व्यतनुत विमलं विपश्चितां प्रीत्यै वेङ्कटनाथमुपासे विबुधवरं तं विचित्रशक्तियुतं संसारसन्तापविषण्णजन्तून् समीक्ष सर्वान् कृपया गुरुर्यः चकार सारावलिदुग्धराशिं तत्पादपद्मं भजतां मनो मे कुमतितमोजालं यः हर्तुं तात्पर्यचन्द्रिकां चक्रे विष्णुपदसंश्रयं तं वेङ्कटचन्द्रं कलानिधिं कलये हृदयङ्गमाबुधानां ईशावास्यत्रयीश्वरो व्याख्या विहितायेन भजेतं वेङ्कटनाथं विपश्चितां प्रवरम् गम्भीरां यः पञ्चकालव्यवस्था हेतुं चक्रे पञ्चरात्रस्य रक्षां कुर्वाणं तं पञ्चकालक्रमार्च्छां सेवे सूरिं पञ्चवक्त्रं कवीनां यामुनमुनिना रचितं गीतासारं गभीररमणीयं व्याचष्टवेङ्कटार्यः विमलमतिं तं विपश्चितं कलयेः कुमतिजनकुयुक्त्या क्लृप्तमुर्व्यां कृपालुः शमयितुमुपरोधं शङ्खचक्राङ्कनादेः सकलजनमनोज्ञां सच्चरित्रस्य रक्षां व्यतनुत गुरुवर्यो यस्तमीडेः कवीन्द्रम् बाह्यान्तरङ्गचोरैर्बाधां जातां निवर्त्य बुधवर्यः निक्षेपस्य समग्रां रक्षां चक्रे नमामि तं नित्यं रक्षां समग्रां विदुषां विधातुं रक्षां रहस्यस्य विनिर्ममेयः तं वादिहंसाम्बुदसूरिशिष्यं वन्दे गुरुं वादिकवीन्द्रसिंहं न्यासतिलकं वितेने रङ्गनरेन्द्रप्रियावहं रम्यं तस्य दशकं च यस्तं त्रय्यन्तार्यं समाश्रये सततं विवृतो वेङ्कटविदुषा विंशत्यायेन विधिविधान्यासः तत्पादपद्मविमुखाः रावणचैत्यानुसारिणो मनुजाः भूम्यामानमवोचत् बुधजनहृद्यं बुधादिपः सूरिः तद्विवृत्तिं च वितेने यस्तं वन्दे यतीन्द्रपदभक्तं यतिपतिफणितीनां भावमेवं विवृण्वन् जयति निगमचूडादेशिकेन्द्रो इति विबुधवरैर्यः सम्यगभ्यर्थितस्थं शरणमशरणोऽहं संश्रये साधुवन्द्यं कदाचिदक्षोभ्यमुनेश्च विद्यारण्यस्य जातं बहुलं विवादं विलिख्य भूपो विबुधाय यस्मै सम्प्रेषयामास तमाश्रयेऽहं तत्त्वमसि नासिनातं विद्यारण्यं मुनिस्तदाक्षोभ्यः अच्छिनदित्यवदत्यः तं सेवे तत्त्वनिर्णये चतुरं कार्यानभाषाकृतगीतिरत्र तत्कल्पकार्चाश्च न पूजनीयाः इत्युक्तवन्तं नृपतेः समक्षं यः प्राक्षिपत्तं गुरुवर्यमीडे जित्वा तु तां भूपसमक्षतः श्री
रङ्गेश्वरस्याध्ययनोत्सवादीन् आकल्पमव्याहतमादिशद्यः तं वेदचूडा गुरुमाश्रयामि आगत्य कृष्टमिश्रः विजितो विबुधेन वीतदर्पोऽभूत् येन कविसिंहगुरुणा तेन सनाथा वयं वृषं सुखिनः समाश्रितानां भववासतेयीं संक्षेप्तुमुर्व्यां श्रुतिशेखरार्यः संकल्पसूर्योदयमद्भुतं यः विनिर्ममे निर्मममाश्रयेतं जित्वा कविं डिण्डिम सार्वभौमं कृत्वा च कृष्टाभ्युदयं मनोज्ञं स्तुतस्तदा तेन गुरुत्तमो यः तमाश्रये सर्वकलास्वतन्त्रम् ततो विनिष्क्रम्य गुरुर्वनाद्रिमुख्यानि तान् यावसथानि विष्टोः नत्वा शठारिं च निशम्य सेतुं रङ्गं पुनर्यो भजदाश्रयेतं श्रीकुम्भकोणप्रभृतीनि विष्टोः स्थानानि चोलेषु मनोहराणि गत्वा प्रणम्य श्रुतिशेखरार्यः यः प्रापकाञ्चीनगरं भजेतं तत्र कश्चिद्विजितः मन्त्रविदायेन सर्पसञ्जीवी तन्नाम चिन्तयामः येन जनानां द्रवन्ति भवसर्पाः विष्णुरथदण्डकं यः वेङ्कटनाथो विनिर्ममे रम्यं वेदान्तदेशिकं तं विमलगुणाढ्यं विभावये हृदये निष्क्रम्य देशिकेन्द्रः रङ्गं द्रष्टुं समुत्सुको भूयः मध्ये तु वैश्यशरणे न्यवसत्यस्तं निरन्तरं कलये तदा निशायां क्षणकान् मदीयान् भुङ्क्ते बलर्क्षस्तुरगस्त्वदीयः त्रैवर्णिकैवमितीरितो यः तमाश्रये साधुनुतं शरण्यम् समर्पितं तेन पयो विशुद्धं निवेद्य देवाय हयाननाय ततः स्वयं स्वीकृतवान् गुरुर्यः तदङ्घ्रिपायाः वयमेव धन्याः गत्वा रङ्गपुरीं यः नत्वा रङ्गेशमागमान्तार्यः स्वस्य गृहे न्यवसत्तं सततं सेवे शठारिपदभक्तम् सद्भिः सादरमर्थितः शमधनैः श्रीमान् दयावारिधिः तत्त्वानां चुलकं रहस्यचुलकं चक्रेः सतां गुप्तये तत्त्वानां पदवीं रहस्यपदवीम् अप्यद्भुतां यो विभुः तं वन्दे कविवादिकुञ्चरघटा कण्ठीरवं देशिकं तत्त्वनवनीतयुक्तं नवनीतमुषोरसावहं रम्यं येन गुरुणा रहस्यत्रयनवनीतं कृतं भजेतमहं चकार तत्त्वत्रयमातृकां यः रम्यां रहस्यत्रयमातृकां च स एव माता च पिता च बन्धुः मित्रं गुरुं मे सकलं च सूरिः रत्नावलिं वितेने तत्त्वानां यस्तमोपहां तस्याः व्याख्याञ्च वेङ्कटार्यः तस्य कृपामेव संस्तुवे सततं रम्यां रमावल्लभनित्यहृद्यां रहस्यरत्नावलिमप्यपूर्वां व्याख्यानरूपां हृदयं च तस्याः चकार यस्तं कलये कृपालुं त्रियुगकुहनापोत्री देवोदयामृतवारिधिः शमितजनता शोकं श्लोकद्वयं यदुदाहरत् अकृतभुवि तद्व्याख्यारूपं रहस्यशिखामणिं शमदमनिधिर्यस्तं सेवे कवीन्द्रशिखामणिम् अञ्जलिवैभवमवदत् विबुधमुदेयो विपश्चितां प्रवरः त्रय्यन्तसूरिवर्यः तस्मै कलयेऽहमञ्जलिं सततं रम्यं प्रधानशतकं निर्मम विबुधैर्निरन्तरं सेव्यं
यः प्राह वेङ्कटार्यः तमहं सेवे प्रधानगुरुवर्यं भवावर्ते भीमे भ्रममुपगतानां प्रतिपदं जनानां रक्षार्थं जगति गतिमन्यामविदुषां प्रकृष्टां यश्चक्रे परमपदसोपानपदवीं प्रपद्येतं वादिद्विरदपृतना सिंहमनघाम् अभयप्रदानसारं यतनुत वेदान्तदेशिको यस्तम् अभयप्रदं नतानाम् अहमुपसेवे भयप्रदं कुदृशाम् आरभ्याद्यं श्रीधरं देशिकानां चक्रे रम्यां सम्प्रदायस्य शुद्धिं सत्त्वस्थानां श्रेयसे देशिको यः त्रय्यन्तार्यं तं श्रये वेङ्कटेशम् उपकारपरम्परां हरेर्यः प्रथयामास सतां समाश्रितानाः उपकारपरेऽपि सर्वजन्तौ उपकारान् कलयन्तमाश्रयेतं सकलजनरक्षणार्थं सरसं यः सारसङ्ग्रहं यतनोत् पङ्क्तिं च देशिकानां कलये परवादिपञ्चवक्त्रं तम् अभिगमनमुखैर्यः पूजयन् देशिकेन्द्रः श्रितविवशमुदारं श्रीपतिं रङ्गपुर्यां स्वपदनतजनानां स्वप्रबन्धान् विवृण्वन् न्यवसद किल वादिध्वान्तभानुं भजेतम् ब्रह्मतन्त्रचतुराय योगिने सर्वतन्त्रचतुरो गुरुत्तमः वेदमौलियुगलं ह्युपादिशत् वादी सिंहमनगं तमश्रये काञ्च्यां ततः कश्चन कोशमन्तं मत्तं यतीशस्य च दूषयन्तं यो ब्रह्मतन्त्रे चतुरो जयत्तं तादृक्षशिष्यं गुरुमानतोऽस्मि 30 वारं श्रावितं येन भाष्यं स्वस्मिन् सम्यक् भक्तिभाजां जनानां प्रज्ञासिन्धुं पङ्कजाक्षार्यपौत्रं तं वेदान्ताचार्यमीडे सदाहं शिरसा हरिदासानां पदरक्षां यो दधार गुरुर्यः दुरितनिवर्तनदक्षा तत्पदरक्षा हि मम शिरो रक्षा यो देशिकः कदाचित् स्वप्ने वरदस्य नियमनात् पुत्रं लेभे रम्यगुणाढ्यं सेवेऽनन्तार्यसूरितनयं तम् रोहिण्याख्ये श्रावणे मासितारे जातस्यार्यस्तस्य पुत्रस्य रङ्गे चक्रे सम्यक् जातकर्मादिकं यः तं सेवेऽहं वेदचूडार्यसूरिं श्राद्धे पितुर्यस्य गुरोः कदाचित् प्रीतिप्रकर्षेण तुरङ्गवक्त्रः अभुङ्क्तशुद्धानि हविंषि साक्षात् तमाश्रयेत्यद्भुतभक्तियुक्तं येनोपनीतो गुरुणा कुमारः यस्मादवापाखिलवेदजातं तस्मै नराः ये रचयन्ति भक्तिं तेषां पदाब्जे प्रवणं मनो मे अवाप्य यस्मात् वरदार्यनाम सूरिः समस्तान्यपि शासनानि यतीन्द्रसिद्धान्तजयध्वजोऽभूत् तं वेङ्कटार्यं सततं भजेऽहम् काञ्चीप्रदेशात् उपजग्विवांसं विवित्सया वीक्षवटुं कृपातः चित्तं रमोपास्तिवरोपलब्धं तस्मै ददौ यस्तमहं प्रपद्ये धनानि शिष्यैः सह तण्डुलेन दत्तानि देव्या सह देशिकेन्द्रः दृष्ट्वा स्वगेहात् बहिरक्षिपद्यः समाश्रयेतं समलोष्टरुग्मम् सम्प्रार्थितः संसदि सूरिवर्यैः पादावणिं रङ्गपतेर्निशायां पद्यैः सहस्रैः गुरुरस्तु वीद्यः तं भावयेऽहं कविसार्वभौमम् रङ्गाधिपेन सम्यक् श्रुत्वा पादावनिस्तुतिं प्रीत्या कवितार्किकसिंहत्वं दत्तं यस्मै गुरुत्तमं सेवे
ग्रन्थैश्चतुस्सप्ततिभिः सहस्रैः चतुस्सहस्र्यर्थं विशेषयुक्तैः यषट्सहस्रस्य चकारवृत्तिं तं देशिकं नौमि शतं सहस्रम् मुनिवानस्य सुकवेः सूक्तेर्व्याख्यां सुधामयीं सुभगां यो देशिको वितेने योगविदं तं विभावये हृदये मधुरकविदिव्यसूक्तेः व्याख्यारूपं य एष गुरुवर्यः मधुरकविहृदयमूचे तमहं वन्देय मधुरकविवर्यम् सारं गुरुर्यः षटकोपसूक्तेः तात्पर्यरत्रावलिमद्भुतार्थां विनिर्ममे निर्ममनित्यधार्यां विभावये तं हृदि वेङ्कटेशं सङ्गृह्य देशिकेन्द्रः हरिपदपूजाक्रमं वितेने यः तत्पदपद्ममुपासे विबुधजनानां शुभं शिरः कुसुमं चक्रे प्रबन्धसारं द्राविडनिगमान्ततत्त्वदर्शीयः आहारनियमगाथाम् आगमचूडार्यमश्रये सततं मूलमनुसङ्ग्रहं यः चरमश्लोकार्थसङ्ग्रहं सूरिः द्वयसङ्ग्रहं चरं यं गाथारूपं चकारतं सेवे गीतासङ्ग्रहगाथा रचिता विदुषा रसावहायेन यज्ञोपवीतपद्यं रमणीयगुणं तमाश्रये नित्यं दशरथनृपसूनोः हृत्यमद्यत्पुरं यः कविकथकमृगेन्द्रः सर्वतन्त्रस्वतन्त्रः अतनुतरमणीयं हंससन्देशरत्रं शरणमिह भजेतं शान्तिवात्सल्यसिन्धुम् सुगुणा सुभाषितानां माला रचिता महात्मनां प्रीत्यै निर्मम सुहृदा विदुषा निगमान्तगुरुं भजामि तं नित्यं तत्त्वार्थसन्देशयुतं वितेने रहस्यसन्देशमतीवरम्यं व्याख्यां च यो माधवसूनू रक्षा हेतोस्तमार्यं शरणं भजेऽहं कृत्वा पराधं कृतिनेऽपि यस्मै दुर्वर्णतां प्राप स लक्ष्मणार्यः पीत्वा शुभं यस्य पदाम्बुपश्चात् सुवर्णतां प्रापतमाश्रयेऽहं भाष्यप्रकाशिकां तां सङ्कटकाले सुदर्शनः सूरिः प्रादाद्यस्मै कृतिने सेवे तं वेदचूलिकासूरिं तां तु गृहीत्वा रात्र्यां तत्तनयाभ्यां समं कथञ्चिद्यः तस्मात् गुरुप्रतस्थे तमहं सेवे समस्तजनमित्रम् सत्यमङ्गलमवाप्य देशिकः देवराजपदसन्निधौ ततः यो वसद्बुधजनाधिपतिः सुतैः तं भजे कविमृगेन्द्रमन्वहम् कृत्वोपनीतो विधिवत्कुमारो सर्वाणि शास्त्राण्यपि देशिकेन्द्रः उपादिशत्यः कृपया तयोस्तं विभावये वेङ्कटदेशिकेन्द्रं श्रीभाष्यटीका सुभगा तदानीं संरक्षिता येन गुरूत्तमेन प्रवर्तिता सन्नतशिष्यवर्गे पदाम्बुजं तस्य शुभं प्रपद्ये गत्वा ततो यादवभूधरेन्द्रं स्नात्वा च कल्याणसरोवरे यः दधार रम्यान् गुरुरूर्ध्वपुण्ड्रान् दयानिधिं तं शरणं भजेऽहं पूर्वं यतीन्द्रं प्रणिपत्य पश्चात् नारायणं चापि रमासमेतं तत्सेवया हृष्टमना गुरुर्यः तत्पादपद्मं प्रणतोऽस्मि नित्यं तत्रैव तस्मै यतिराजवीक्षा पात्राय पुत्राय च हर्षयुक्तः दिव्यप्रबान्धार्थमुपादिशद्यः तं वेदचूडा गुरुवर्यमीडे आशास्य देशस्य तदा समृद्धिम् आम्नाय चूडा गुरुसार्वभौमः पूर्वोषितं स्थानमवापयस्तं पूतं बुधानां प्रवरं भजेऽहम् अभीतिहेतुस्तुतिमद्भुतार्थां रम्यां गभीरामतनोद्गुरुर्यः तद्भक्तिपूताः मनुजाः पृथिव्यां महानुभावा मम वंशनाथाः जित्वा तुरुष्कान् भुवि गोप्पनेन्द्रः रङ्गाधिपं स्थापितवान् स्वदेशे इत्येवमाकर्ण्य गुरुः कवीन्द्रः हृष्टो भवत्यस्तमहं प्रपद्ये ततः स्वदेव्या तनयेन साकं शिष्यैरनेकं सह देशिको यः
उपागमत्रङ्गपुरीमुदारां तं वादिसिंहं प्रणमामि नित्यं प्रणम्य रङ्गाधिपमात्मगेहं सम्प्राप्य वेदान्तयुगं समग्रं प्रवर्तयन् भक्तिमताम्बुधानां प्रीतो बभौ यस्तमहं भजामि कीलकाब्दे धनुर्मासे पञ्चम्यां शुक्लपक्षके तत्तारे शिल्पिराजं तम् अजयत् देशिकाग्रणीः संश्लेष्टं स्वकृते पीठे विग्रहं तं तितिक्षति शिल्पिराजे समभवत् कपोले रुधिरं गुरोः तं शिल्पिराजं कविसार्वभौमः जित्वा तदा विग्रह आविरासीत् शिल्पार्थसाराख्यमपूर्वशास्त्रं चक्रे गुरुर्यस्तमहं प्रपद्ये यः प्रीत्या रङ्गनाथस्य ज्ञानमुद्रां च पुस्तकम् अवापचिन्नभूतं तं वन्दे वेदान्तदेशिकं शुद्धां गभीरां सुमनो निषेव्यां रम्यां रहस्यत्रयसार गङ्गाम् उत्पादयामास कृपानिधिर्यः तं वेङ्कटेशं सततं भजेऽहम् सम्प्रीडनार्थं शरणागतानां विनिर्मितं वेङ्कटदेशिकेन भवान्धकारक्षपणप्रवीणं सेवे रहस्यत्रयसारदीपं तद्विषये जातानां कविकरिसिंहः समस्तशङ्कानां व्यतनुत यः परिहारं वेदान्तार्यं भजामि तं नित्यं यः सारभूतवेदी सारज्ञानामुदे गुरुप्रवरः समतनुतसारसारं सारज्ञनिधिं तमाश्रये सततं श्रीवेङ्कटार्येण कृताः प्रबन्धाः संख्यातुमुर्व्यां विबुधैर्न शक्याः तत्रैकमेकं परिशीलयन्तः धन्यानरास्ते धरणीं पुनन्ति श्रीरङ्गे शरदशतं प्रणिपतन् रङ्गेशपादाम्बुजं स्वस्मिन् भक्तिमतां सतां प्रकटयन् सोक्तीः सुधास्यन्दिनीः गर्वं चक्षपयन् मुहुः कवि घटा कण्ठीरवो वादिनां श्रीमान् यस्तनयेन साकमवसत् तं वेङ्कटेशं भजे शुभनयनकपोलं शुभ्रयज्ञोपवीतं कमलसदृशपाणिं कान्तबाहान्तराळम् उचितपदनिविष्टान् ऊर्ध्वपुण्ड्रान् दधानं श्रुतिशिखरगुरुं तं सूरिवन्द्यं भजेऽहं वेदान्तदेशिकविभो विनयोपपन्नघण्टावतारकरुणाकरशान्तिसिन्धो श्रीवेङ्कटेशगुरुवर्यकवीशसिंहेत्येवं पठन् तरति संसृतिवारिराशिं देशिको निगमान्तार्यात् तद्भक्तात् सात्विको जनः तत्सूक्तेश्च प्रबन्धोऽन्यः नास्ति नास्ति महीतले अपरिचितसम्प्रदायैः अविदितयतिराजसूक्तितात्पर्यैः अशमितकुदृष्टिगर्वैः अलमलमन्यैरनागमान्तार्यैः स्मरति निगमचूडादेशिकेन्द्रं मनो मे वदति मम निकामं तस्य नामानि जिह्वा नमति मम शरीरं तत्पदाब्जे मनोज्ञे तदिह परिणतं मे तादृशं भागधेयं जयति निगमचूडादेशिकेन्द्रो दयालुः जयति सुमतिसेव्या शोभना तस्य शुक्तिः जयति शुभगुणं तं शीलयन् सूरिसङ्गः जयति वसुमतीयं तस्य सञ्जारधन्याः विश्वातिशायिने विश्वामित्रगोत्राम्बुधीन्दवे विष्णुघण्टावताराय वेङ्कटेशाय मङ्गलं कल्याणगुणभूषाय कामितार्थप्रदायिने कमनीयशरीराय कविसिंहाय मङ्गलं वेदचूडापरिष्कारसूक्तिमालां वितन्वते वेदचूडार्यवर्याय विबुधेन्द्राय मङ्गलं स्वजिह्वाग्रसमासीन तुरङ्गाननहेषितैः सुनिरस्तविपक्षाय श्रुत्यन्तार्याय मङ्गलं मङ्गलाकृतये विश्वमान्याय निधये सताः मत्स्वामिने त्रयी मौलिदेशिकायास्तु मङ्गलम्
इतीरितां रसावहां विशुद्धचेतसां सतां त्रयी किरीटदेशिकेन्द्रवैभवप्रकाशिकां समस्तकल्मषापहां सकृत्पठन्ति ये नराः तरन्ति ते भवं बुधिं क्षमादया शमान्विताः सम्पूर्णा निगमान्तार्यवैभवस्य प्रकाशिका श्रीनिवासमहासूरिरचिता बुधसम्मता इति श्रीवाधूलकुलतिलक श्रीनिवासापरनामधेय श्रीमच्छण्डमारुतदोड्डयाचार्य विरचिता संस्कृतरूप श्रीमद्वेदान्तदेशिकवैभवप्रकाशिका सम्पूर्णा कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।